सहस्रं प्रथमस्तवकम्। अखिल जगन्मातो मा तमसा तापेन चाकुलानस्मान् अनुगृह्णात्वनुकम्पा सुधार्द्रया हसितचन्द्रिकया निखिलेषु प्रवहन्तीं निरुपाधिविमर्शयोगदृश्योर्मिम् अजरामजाममेयां कामपि वन्दे महाशक्तिं सा तत्त्वतः समन्तात् सत्यस्य विभोस्तथा तपःशक्तिः लीला महिला वपुषा हैमवती तनुषु कुण्डलिनी परमः पुरुषो नाभिः लोकानां सत्य उच्यते लोकः परितस्ततः सरन्ती सूक्ष्मा शक्तिस्तपोलोकः अन्तर्गूढार्थानां पुरुषाग्निर्धूमकल्प उद्गारः शक्तिज्वालाः परितः प्रान्ते श्वभवज्जनो लोकः अतिसूक्ष्मधूमकल्पं लोकं ततमाख्ययान्ययानाकम् एतं ततोऽपि सूक्ष्मा व्याप्तान्तरतः पराशक्तिः धूमान्तरोष्मकल्पा शुद्धज्वालोपमा च या शक्तिः तां दिवमाहुः केचन परमं व्योमापरे प्राहुः उर्गीर्णधूमकल्पो योऽयमपारो महान् जिनो लोकः व्योमान्तरिक्षगगनप्रभृतिभिरभिदाभिराहुस्तं प्रान्तेषु कोऽपि शक्तेः पृथगात्मा वियदुपाधिसङ्गेन परमात्मनो विभक्तः स्वयमभिमन्ता विनिष्पेदे दक्षः परोक्षमुदितः पन्था एष त्विषां जनो लोकः तद्गर्भे लब्धात्मा कथिता दाक्षायणी शक्तिः सत्याः प्रागपि शक्तेः प्रादुर्भावः स कीर्त्यते प्रथमः ईशाभिमानमय्याः पृथगभिमानित्वनिष्पत्त्या आकाशस्य सुतैवं लक्षणया वस्तुतः प्रसूः शक्तिः अदितेर्दक्षो दक्षात् अधितिरिति श्रुतिरभादैवं जगतां माता पितरौ सती भवौ केऽपि पण्डिताः प्राहुः अदितिप्रजापतीतौ अपरेषां भाषया विदुषां दिव्यपुमाकृतिमीशे बिभ्रति लीलार्थमस्य रमणाय दिव्यवनिताकृतिं सा बभार माता च भुवनानां भासुरहेमाभरणां बहुशोभामीश्वरप्रमोदकलां मूर्तिं पावनकीर्तिं तां हैमवतीम् उमामाहुः तस्य प्रथमः साक्षी भुवनजुषां नयनशालिनां मध्ये वपुषः किलाद्रिसुदृशो निरुपमपुण्यो निलिम्पपतिः पल्लवमृदुवेदिगतज्वलनपवित्रं महार्घमणिकान्तं नवचन्द्रखण्डसौम्यं शिवसुदृशस्तत्स्मरामि वपुः केचन गौरीं देवीं शीतार्द्रे देवतात्मनो जातां कथयन्ति स्त्रियमुत्तमलावण्यस्वादितो गण्यां सत्यैव भवतु सेयं कथा तथापि प्रभाषितां भक्तैः तां मूर्तिमादिसुदृशो जानीयात् कमपि तेजोंशं मन्यन्ते केऽपि घनं पर्वतमुक्तं निगूढया वाचा प्रादुर्भवति गभीरध्वनि रविशह्यायतः शक्तिः आकाशो गोलेभ्यो यद्वितरति निजरजश्च यादन्नं नेशाय कीर्त्यते सा संसारे दक्षयागकथा व्याप्तापि यन्निगूढा बहिरीक्षकबुद्ध्यपेक्षया नष्टा शक्तिर्यागे तस्मिन् अवसानं तदुदितं सत्याः पर्वतनाम्नो वैदिकभाषायां यदीयम् अतिबला शक्तिः घनतो भवति व्यक्ता तदभिहितं पार्वतीजननं तेजोंशतः शिवविहा
हिमाचले अनुग्रहाय भूमिजुषां दत्तो यत्सान्निध्यं लीलाचारित्रमन्यदिदम् एतासाम् आर्याणां जानन्तः शास्त्रसम्मतं भावं जानीयुर्भवमहिषीं भुवनानाम् अम्बिकां देवीम्। श्री भगवान् महर्षि रमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृता उमासहस्रे प्रथमस्तबकः।